नमो नमः। अहम इला घेला। अहम वेदशालायाः छात्रा अस्मि। तस्य अहम गर्वम् अनुभवामि। आचार्यः तस्य संस्कृतपठनस्य 100 शिबिरं समापनं कृतवान् चेत् वयं सर्वे आनन्दिताः आस्म। अतः तस्मै अभिनन्दनम् अर्पणं कर्तुम् अहम् अत्र उपतिष्ठामि। नमो नमः आचार्यः, नमो नमः रमेश महोदयः, अजित महोदयः, माया भगिनी इत्यादि असंख्य सहपाठिनां नमनं कृत्वा अस्माकं वर्गस्य प्रारम्भः भवति स्म। यद्यपि वयं साङ्गणिक वर्गे सन्ति, तथापि अर्जुन महोदयः प्रत्येक छात्रायाः समीपे अस्ति। संस्कृतस्य प्रचाराय नैजं सर्वं ददाम्यहम् इति सूत्रेण तेन जीवने चरितार्थं कृतवान्। तस्य प्रेमेण एवं प्रयत्नेन अतिलघुकालः मध्ये वयं वेदशालायाः सस्यं विशालः वृक्षम् अभवन्। वयं सर्वे वेदशालायां मिलित्वा संस्कृतस्य पठनं, सम्भाषणं, संवादः, सह अध्ययनं च कुर्वन्ति। अस्माकं संस्कृतस्य प्रवासम् आनन्देन अभवन्। तस्य श्रेयः केवलम् अर्जुनन् महोदयं दद्मः। अहम् अपि आचार्यस्य पदचिह्ने चलितुं प्रयत्नं करिष्यामि। हे गुरु, सर्वदा आशिषं वर्षयतु। नमो नमः।